व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं प्रथमाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। तत्र स्वरितेनाधिकारः इति सूत्रस्य व्याख्यानं सम्पन्नम्। तत्र तस्मिन् विचारसमये अल्पे योगा इत्यत्र अल्पे इत्यस्य साधुत्वविषये यः अस्माभिः यत् कथितमासीत् तत् शोभनं नासीत्, अतः पूर्वम् अद्य तस्मिन् विषये किञ्चित् वदामि। अस्माभिः यः उक्तमासीत् यत् अल्प इत्यत्र सर्वनाम संज्ञात्वारूपं विधाय अनन्तरं तत्र जसि सति ततः शी इत्यादेशे कृते अल्पे इति सिद्ध्यति, तत्समीचीनं नास्ति। अभी तदर्थम् एकं सूत्रमेव, यत् सूत्रं ह्यः अस्माभिः विस्मृतमासीत्। प्रथमचयाल्पार्धकतिपयने माश्च। प्रथमचरमतयाल्पार्धकतिपयने माश्च इति सूत्रे अल्पशब्दस्य अर्धशब्दस्य च तत्र कथनं वर्तते। अतः तेन सूत्रेण जस् परे विकल्पेन सर्वनाम संज्ञा भवति अल्पशब्दस्य। सर्वनाम संज्ञायां जातायां तस्मात् परा या जस् विभक्ति तस्याः स्थाने तत्र जसा शी इति सूत्रेण शी इत्यादेशे सति अत्र तत्र शी इत्यत्र स्थाने भावेन प्रत्ययत्वधर्म आदाय शकारस्य न शक्वतद्धिते इत्यनेन लोपे च कृते सति गुणे अल्प इति रूपं सिद्ध्यत्येव स्वतः। अत्र कश्चन दोषः नास्ति इति यः एतस्मिन् विषये तत्सूत्रम् अस्माभिः विस्मृतमासीत्, अतएव तद्व्याख्यानं पूर्वदिने यज्जातं तत्शोभनं नासीत्, अतएव तस्य दोषस्य शमनाय अद्य एतत्समाधानम् अन्यजनेन दत्तं। तदर्थं क्षमामपि याचते अयं जनः। अद्य अनुदात्तगीत आत्मनेपदम् इति सूत्रविषये चिन्तनीयमस्ति। अनुदात्तगीत आत्मनेपदम् इति सूत्रं किं करोति एतस्मिन् विषये सर्वत्र प्रतिपादितमस्ति। तत्र काशिका ग्रन्थे पूर्वं कीदृशः विचारः एतस्मिन् सूत्रे वर्तते तत्रोच्यते। अत्र सूत्रे उक्तमस्ति यत् अविशेषेण धातोः आत्मनेपदं परस्मैपदं च विधास्यते तत्रायं नियमः क्रियते। अनुदात्ते तो ये धातवः गीतस्य तेभ्यः एव आत्मनेपदं भवति, नान्येभ्यः। अनुदात्तेभ्यः आस आस्ते वस वस्ते ङेभ्यः खल्वपि शों सूते शीं शेते इत्येवं विचारितं वर्तते। तात्पर्यम् इत्थमस्ति यत् ये तिङः सन्ति
तेषां लः परस्मैपदम् इति सूत्रेण पूर्वं तत्र परस्मैपदसंज्ञायाः विधानं भवति, अनन्तरं तगानावात्मनेपदम् इत्यनेन तं प्रबाध्य तं प्रत्याहारे समागताः ता आतां झाथास आथां भम इडवहि महि एतेषां तत्र लादेशानाम् अथ च शानच् कानच् अनयोः तत्र आत्मनेपदसंज्ञा भवति। अनन्तरम् अतएव अत्र अविशेषेण धातोः आत्मनेपदं परस्मैपदं च विधास्यते इति कथनं वर्तते काशिकाकारस्य। यतो हि तत्र तादयः आत्मनेपदसंज्ञकाः टिवादयः तत्र टिप् इत्यत्र मस् पर्यन्तं ये लादेशाः सन्ति ते परस्मैपदसंज्ञकाः, अतः अविशेषण सामान्यतया विधानं प्राप्तं भवति। यत्र इदं सूत्रं नियमं विधाति अनुदात्तेतः ये धातवः गीताः ये धातवः तेभ्यः आत्मनेपदं नियम्यते। आत्मनेपदस्यैव तत्र विधानं भवति, अन्येषां न भवति। एतद् व्याख्यानमत्र विहितं वर्तते। अनुदात्तङ्गित आत्मनेपदं यत् सूत्रं वर्तते ततः तत्र एतस्य प्रवृत्तेः पूर्वं किं भवति किं न भवति तावत् विचारणीयमस्ति। यथा ते विकरणप्रत्ययाः सन्ति, विकरणप्रत्ययाः तावत् यथा भवति अत्र कर्तरिषप्, एवमेव तत्र दिवादिभ्यः शन्, तुदादिभ्यः शः, स्वादिभ्यः श्नुः, एवं एते तत्र विकरण प्रत्यय विधायकानि तत्सूत्राणि सन्ति। तत्र पूर्वं विचारः करणीयः। तत्र विचारः भवति यत् एतेषां विकरणप्रत्ययानां यद् विधानं भवति तत् कीदृशं विधानं भवति। यथा अत्र पूर्वं वर्तते कर्तरिषप् शप् प्रत्यय, अत्र सार्वधातुके इत्यस्य अनुवृत्ति भवति, यतो हि ततः पूर्वं सार्वधातुके यक् इति सूत्रं वर्तते। तो कर्तृर्थे सार्वधातुके परे धातोः शप् स्यात् इत्यर्थः एतस्य निष्पद्यते। अत्र धातोः इति अधिकारः कथम् आगच्छति, यतो हि धातुः इति सूत्रम् एतस्मात् सूत्रात् पश्चात् वर्तते। धातोः इति सूत्रं तृतीयाध्यायस्य प्रथमपादस्य 91तमं सूत्रं वर्तते। कर्तरिषप् यत् सूत्रं वर्तते तत् 68तमं सूत्रमस्ति। किन्तु अत्र धातोः अनुवृत्ति या भवति सा धातोः कर्मणः समानकर्तिकादिच्छायां वा इत्यस्मात् सूत्रात् अत्र धातोः इत्यस्य अनुवृत्तिर्भवति। फलतः तस्य अनन्तरं यानि सूत्राणि सन्ति तानि तत्र धातोः एव कार्यं कुर्वन्ति।
यत्र च क्वचित् बाधकत्वं वर्तते तत्र धातु इत्यस्य सम्बन्धः न भवति। यथा सुप आत्मने क्यच इति सूत्रं वर्तते, अत्र सुप इत्यस्य कथनात् धातु इत्यस्य सम्बन्धः न भवति। एवमेव सुपः इत्यस्य यत्र यत्र अनुवृत्तिर्भवति तत्र तत्र तस्य सम्बन्धः न भवति। अपि च अग्रे धातु रेकाचो हलादेः क्रियासंहारे यङ् इत्यपि सूत्रं वर्तते, तस्मादपि अत्र धातु इत्यस्य अनुवृत्तिः भवितुम् अर्हति। अत्र प्रश्नः भवति, तर्हि धातोः इत्यस्य अनुवृत्तिः धातोः कर्मणः समानकर्तृच्छायां वा इत्यस्मात् भवतु, आहोसित धातुरेकाचे क्रियासंहारे इत्यस्मात् भवतु इति प्रश्नः भवति। एतस्य समाधानम् एतदेव मंतव्यं, यतो हि धातोरेकाचो हलादे क्रियासंहारे यङ् इति सूत्रं पश्चात् पठितं वर्तते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रं पूर्वं पठितं वर्तते। अनन्तरपठितत्वात् सामीप्यात् धातोरेकाचो हलादे क्रियासंहारे यङ् इत्यस्मादेव अत्र धातुरित्यनुवृत्तिर्भवति, तर्हि न कश्चन दोषः इति वक्तुं शक्यते। कर्तर्थे सार्वधातुके परे शप् इत्यर्थः क्रियते चेत् कर्तर्शप् इत्यस्य तथैव दिवादिभ्यः शन इत्यस्यापि तथैव अर्थः स्यात्। एवमेव कर्तर्शप् इत्यारभ्य तत्र अत्र कुशिरजोः प्राचां शन परस्मैपदं च इति सूत्रं यावत् यानि सूत्राणि सन्ति तानि सर्वाणि सूत्राणि विकरण प्रत्यय विधायकानि सन्ति, किन्तु एते शपि तत्र कर्तर्शप् दिवादिभ्यः शन वा भ्राश भ्लाश भ्रम क्रम क्लम त्रसि त्रुटि लशः यशोरुपसर्गात् संयसश्च स्वादिभ्यः उष्णुः श्रुवाशी च अक्षोन्यतरस्यां तनुकरणे तक्षः रुदादिभ्यः शः रुदादिभ्यः श्नम् तनादिकृभ्यः उः धिन्वीकृण्व्योरच क्रादिभ्यः श्नः क्रादिभ्यः श्ना स्तंभु स्तन्भु स्तुन्भु स्कंभु स्कुन्भु स्कुञः श्नुश्च। एवं तत्र लिंगाशिष्यं न एवं तत्र रुदा एते सर्वे एतानि सर्वाणि अपि सूत्राणि तत्र तत्र विकरण प्रत्ययस्य विधायकानि सन्ति। यत्र च सामान्य रूपेण समेषाम् अर्थः तथैव कर्तर्थे सार्वधातुके परे धातोः प्रत्ययः स्यात्, अर्थात् शप् प्रत्ययः स्यात्, शन प्रत्ययः स्यात्, श्नु प्रत्ययः स्यात्, श प्रत्ययः स्यात्, श्नम् प्रत्ययः स्यात्, उ प्रत्ययः स्यात्, श्ना प्रत्ययः स्यात्। अत्र चेत् सार्वधातुके इत्यस्य अनुवृत्तिः न क्रियते, तर्हि किं स्वरूपं स्यात् एतेषां? तर्हि कर्तर्शप् इत्यस्य धातोः शप् भवति कर्तर्थे प्रत्यये परे इति एतस्य सूत्रस्य अर्थः स्यात्। सार्वधातुके यक् इत्यतः सार्वधातुके इत्यस्य अनुवृत्तिः यदा न क्रियते। फलतः तत्र यथा भूधातुः भवति तस्मात् अत्र कर्तरि लकारः लट् लकारः भवति। भूल इत्यवस्थायामेव अत्र शप् स्यात्। यथा स्यतासि लृटोः अत्र लृ लुट् परे एव तत्र स्य प्रत्ययः तासिति प्रत्ययः भवति शपं प्रभाति। तो ही तत्र पूर्वं शप् प्रत्ययस्य प्राप्तिः भवति। यदा सार्वधातुके विषये एव
तत्र भवति फलतः अत्र शताशीलिटितस्य तत्र लिरिटो ग्रहणस्य तात्पर्यं किं स्यात्? यद्यपि तत्रापि तात्पर्यं भवितुमर्हति, अर्थात् लृस्थानिकः यः लादेशः, लुटस्थानिकः यः लादेशः, तस्मिन् परे अत्र स्य इति प्रत्ययः, तास् इति प्रत्ययः क्रमशः भवतः इत्यपि वक्तुं शक्यते। किन्तु सामान्येन यदा कर्तरि प्रत्यये शप् भवति इत्युच्यते तदा एकः दोषः आपतति, यत् लावस्थायामेव चेत् तत्र विकरणप्रत्ययः क्रियते, अनन्तरं यदा तिवादीनां तादीनां विधानं क्रियते तदा तेषां तत्रापि कश्चन दोषः स्यात्। यथा अत्र तुदधातुः भवति, तुदधातुः तत्र परस्मैपदी वर्तते, किन्तु यदा तुद धातोः लट् प्रत्यये सति तुद ल इत्यवस्थायां यदा तुदादिभ्यः श प्रत्ययः क्रियते तदा तुद अ इत्यवस्थायां यः श प्रत्ययः स षित् वर्तते, तिङ् सार्वधातुक सूत्रेण स तस्य सार्वधातुक संज्ञा भवति, अनन्तरं सार्वधातुक वपित् इति सूत्रेण तत्र ङिद्वद्भावे सत् ङित्वम् आयाति। फलतः तस्मात् परः ङितः परः यः लकारः वर्तते तस्य स्थाने आत्मनेपदस्य विधानं स्यात्। एवं मनसि विचार्य तत्र कात्यायनः वदति विकरणेभ्यः प्रतिषेधः, विकरणेभ्यः तत्र परः यः लकारः तस्य स्थाने परस्मैपदानां विधानं न भवेत् इति कृत्वा तत्र प्रतिषेधः करणीयः। विकरणेभ्यः प्रतिषेधः, विकरणेभ्यः प्रतिषेधो वक्तव्यः। चिनुतः, सुनुतः, सुनीतः, लुनीतः, अत्र चिय चयने धातुः, सुय अवशवे धातुः, एवमेव लूय छेदने धातुः। अत्र तस् प्रत्ययस्य ग्रहणं कृतं वर्तते। अत्र चिनुतः इत्यत्र, सुनुतः इत्यत्र, लुनीतः इत्यत्र ङित्वात् अत्र आत्मनेपदं स्यात्, अत्र दोषः भवति। अतः विकरणेभ्यः आत्मनेपदः लस्य स्थाने आत्मनेपदस्य विधानं न भवति इत्येव रूपेण किञ्चित् वाक्यं कल्पनीयम् इति प्रश्नः भवति। अत्र एतस्मिन् विषये कैयटः प्रतिपादयति लादेशेषु कृतेषु नियमात् पूर्वं नित्यत्वाद् विकरणाः तेषां सार्वधातुकमपिति इति ङित्वात् तिदेशात् आत्मनेपद नियमः अनेन प्राप्नोति यथा अस्माभिः पूर्वं प्रतिपादितं तथैव अत्रापि विचारः वर्तते। अत्र एकः प्रश्नः भवति, यतो हि अत्र एतत् सूत्रं नियमसूत्रं वर्तते, तो नियमसूत्रम् अत्र नियमनं कस्य विदधाति? तत्र तिप्तझि सिप्तस्था एतेषामेव, यतो हि अत्र एते सर्वेपि तत्र नियमाः तत्र प्राप्ताः भवन्ति विधिसूत्रविषये। यथा अत्र वर्तमाने लट् तत्र लकारस्थाने तिवादयः भवन्ति, तत्र शेषे प्रथमा इति तत् नियामकम्, अनन्तरं द्विवचनैकवचने इत्यत्र अपि नियामक एतदपि सूत्रं वर्तते, अनन्तरम् अनुदात्तङ्गित आत्मनेपदम्। एतेषां समेषां नियमसूत्राणां तेभ्यः सूत्रेण एकवाक्यता क्रियते। तेन धातोः विहितस्य लकारस्य स्थाने प्रथम पुरुषस्य एकवचनस्य
आत्मनेपद संज्ञकस्य तो इत्यस्य विधानं भवति। एवं भूतः तत्र एवं भूता एकवाक्यता तत्र कल्प्यते, एकवाक्यता कल्पनेन अत्र एवं भूतः अर्थात् तस्य निष्पद्यते। फलतः तस्मिन् पक्षे अत्र दोषः न भवति, यतोहि पूर्वं लकारस्य स्थाने तत्र ये प्रत्ययः अत्र आत्मनेपदसंज्ञाः तेषां वा प्रसिद्धसंज्ञानां वा विधानं भवति। इत्थं भवितुमर्हति। अत्र एतस्मिन् विषये नागेशभट्टः प्रतिपादयति एकवाक्यता पक्षस्तु भाविसंज्ञाश्रयण क्लेशदुष्टः इति भावः। अर्थात एकवाक्यता पक्षः भाविसंज्ञाश्रयण क्लेशदुष्टः अस्मात् हेतोः तस्य अत्र आश्रयणं न क्रियते। पक्ष प्राप्त परस्मैपद निवर्तकतया चास्य नियमत्वम्। यतोहि पक्ष प्राप्तं यत् आत्मनेपदं तस्य निवर्तकतया अस्य नियमत्वं स्वतः सिद्ध्यति। एवं तत्र पद्धतिः युष्मदिस्पदे समानाधिकरस्थाने मध्यमः इति सूत्रविषये कैयटेन प्रतिपादितम् इति नागेशभट्टः प्रतिपादयति। अत्र यः दोषः दत्तः आसीत् यद् गीतः इत्यात्मनेपदं प्राप्नोति चिनुतः श्रुतः नुनीतः इत्यत्र एतस्मिन् विषये भाष्यकारः प्रतिपादयति नैष दोषः नैवं विज्ञायते ङकार इत् यस्य सोऽयं गित् इति गीतः। अर्थात् अनुदात्तङ्गित आत्मनेपदम् इत्यत्र अनुदात्तश्च ङिच्च अनयोः समाहारः अनुदात्तङ्गित् तस्मात् अनुदात्तङ्गितः एवं तत्र समासः वर्तते। ङित् इत्यत्र ङकारः इत् संज्ञकः यस्य सः ङित् एवं रूपेण तत्र बहुव्रीहि समासः नास्ति, अपितु तत्पुरुषसमासः। अत्र ङकारः इति ङित् इति भाष्यकारः प्रतिपादयति। यतोहि यदा बहुव्रीहि समासः क्रियते तदैव अयं दोषः आपतति, यः दोषः भवद्भिः दत्तः। यतोहि एवं न वक्तुं शक्यते यत् पूर्वं तिवादीनां विधानम् अनन्तरं तत्र शपादीनां प्राप्तिर्भवति। यतोहि तत्र अत्र विकरणप्रत्ययाः सन्ति, ते नित्याः। कृतेपि लादेशे प्राप्ताः भवन्ति, अकृते प्राप्ताः भवन्ति। कृता कृतप्रसंगी विधि नित्यः इत्यस्मात् हेतोः अत्र नित्यत्वात् पूर्वं विकरणानां विधानं भवति, अनन्तरम् एतेषां विधानम्। अनन्तरं तत्र अयं दोषः आपतति। भाष्यकारः समाददाति अत्र ङकारः इत् यस्य सः ङित् एवं रूपेण एतस्य बहुव्रीहि नास्ति, अपितु अत्र तत्पुरुष समासः वर्तते। ङ इत् इति ङित्, ङकारः इत् इति ङित्। अर्थात् अत्र प्रश्नः भवति बहुव्रीहि समासो वा भवतु तत्पुरुष समासो वा भवतु, अत्र को लाघवः? एतस्मिन् विषये कैयटः प्रतिपादयति अन्य पदार्थापेक्षणात् बहुव्रीहिः बहिरंगः तत्पुरुषो तु वर्ति पदार्थ प्रधानत्वात् अंतरंगः। वसिद्धं बहिरंगम अंतरंगे इति नियमस्य आश्रयणात् अत्र अंतरंगः बहुव्रीहि समासः भवति, बहिरंगः अंतरंगः तत्पुरुष समासः भवति, बहिरंगः बहुव्रीहि समासः न प्रवर्तते असिद्धत्वात् एवं प्रतिपादयति। किंतु ङकारः इति ङित् तो केवलात् इत संज्ञकात् गकारात् आत्मनेपदस्य विधानम् असंभवम्। फलतः अत्र धातोः इत्यस्य आश्रयणात् अत्र नहीं, तत्र केवलं तत्र शब्दात् शब्दं विशेषं मत्वा अत्र तदन्त विधि भवति।
तो गिदन्तात् शब्दात् आत्मनेपदम् एवं आश्रयण विधीयते। गिदन्तात् शब्दात् आत्मनेपदं भवति। कैयटः कथयति केवलाच्चङ्गकारादितः आत्मनेपदः सम्भवात् सामर्थ्यात् तदन्त विधेर्वा गिदन्तः आश्रियते तेन गिदन्तात् आत्मनेपदम्। गिदन्तात् शब्दात् आत्मनेपदं भवति। तो गिदन्तः शब्दः उपस्थितत्वात् धातुः भवति। तस्मात् हेतोः गिदन्तात् धातोः आत्मनेपदस्य नियोनं भवति इति वक्तुं शक्यते। तो गिदन्तात् धातोः भवति। तो गिदन्तः धातुः कः भवति? तत्र यः गित् वर्तते शिङ् धातुः वर्तते, एवं इङ् अध्ययने धातुः वर्तते, एवं भूता ये धातुः शोङ् प्राणि प्रसव इति धातुः वर्तते। अत्र गित् इति कथने अर्थात् तत्र बहुव्रीहि समासाश्रयणे तत्पुरुषाश्रयणे वा अत्र को विशेषः? तत्र विशेषः अयमेव भवति तत्पुरुष समासस्य आश्रयणात् तत्र साक्षात् यः ङित् वर्तते तस्य ग्रहणं भवति। यत्र आरोपित ङित्वं वर्तते तस्य ग्रहणं न भवति। गकारः इति यस्य सः इति कथनेन तत्र कश्चन आरोपितस्यापि ग्रहणं भवितुमर्हति इति कृत्वा तादृशस्य व्याख्यानस्य आश्रयणं कृतम् अत्र कैयटेन। अतएव अत्र प्रतिपादयति यत्र आतिदेशिकस्य अत्र ग्रहणं न भवति। एवं अत्र विचारः भवति। अत्र अपरमपि समाधानं ददाति भाष्यकारः, अथवा उपदेश इति वर्तते। उपदेशे योङ्गित् अनुदात्ते च तस्मात् भीतस्य लस्य लादेशस्य आत्मनेपद तस्य तत्र आत्मनेपदस्य नियमनं भवति, अर्थात् आत्मनेपदस्य तत्र विधानं भवति। अत्र उपदेशे इति कथनात् उपदेशे योगित आत्मनेपदं तस्यैव ग्रहणं भवति। आतिदेशिकस्य ङित्तस्य ग्रहणं न भवति। श प्रत्यये शन प्रत्यये श्ना प्रत्यये श्नु प्रत्यये यद् ङित्वं वर्तते तत्र आतिदेशिकं वर्तते। उपदेशे इति कथनादपि तस्य समाधानं भवितुमर्हति। अथ च तत्र एवं रूपेण तथा समाधानं वक्तुं शक्यते यत् उपदेशे योगित आत्मनेपदं स्यात् न तु आतिदेशिक ङित्तेभ्यः आत्मनेपदं भवति इति आश्रयते। किन्तु अत्र पक्षे किं स्यात्? अत्र विषये पुनः अपि भाष्यकारः प्रति अथवा उक्तमेतत् सिद्धं तु पूर्वस्य कार्यातिदेशात्, अर्थात उपदेशे इति कथनस्यापि आवश्यकता नास्ति। सिद्धं तु पूर्वस्य कार्यातिदेशात् इति पूर्वम् उक्तमासीत्। एतस्य व्याख्यानम् उद्योतकारः कथयति पूर्वपदस्य परभिन्न परत्वात् पचेते इत्यादो आतो ङितः इति भवत्येव। अत्र कार्यादेशः तत्र आताम् इति आदेशः भवति। तर्हि आतो ङितः इति सूत्रेण तत्र ङिद्वद्भावः भवति इत्युक्तं वर्तते। तस्य कथनात् यत्र
अनतिदेशिकं ङित्त्वं वर्तते तस्यैव आश्रयणम् आतिदेशिकस्य ङित्त्वस्य आश्रयणम् अनया रीत्या न भवति। अन्यथा आताम् इत्यत्रापि तत्र सार्वधातुकस्य तत्र ङित्त्वं कथं कथेय। अतः अत्र आदेशिकस्य ङित्त्वस्य ग्रहणं न भवति, औपदेशिकस्यैव ङित्त्वस्य ग्रहणं क्रियते। अनेन सिद्धं तु पूर्वस्य कार्यदेशात् इत्यनेन प्रतिपाद्यते। अत्र प्रश्नः भवति, भवतु नाम तत्र न भवतु, किन्तु यत्र साक्षात् ङित्त्वं वर्तते यस्मिन् विकरण प्रत्यय तत्र तु तथा स्यादेव। यथा चङ् प्रत्यय अङ् प्रत्यय चिलि स्थाने कदाचित् चङ् भवति कदाचित् अङ् भवति। तो चङ् इति प्रत्ययः अङ् इति प्रत्ययः साक्षात् ङित् वर्तते। तर्हि चगन्तात् अङन्तात् अत्र आत्मनेपदस्य विधानं स्यात्, तत्र किं करणीयम्? तद्वारणाय अत्र समाददाति भाष्यकारः, एवं तर्हि धातुः इति प्रकृतं वर्तते, अर्थात् तत्र धातुः इत्यस्य अनुवृत्तिर्भवति। धातुः इत्यस्य अनुवृत्तेः सत्त्वात् धातोरेव लकाराणां विधानं भवति। धातोरेव विहितस्य लस्य स्थाने अङ्गानां तत्र लादीनां स्थाने अत्र आत्मनेपदस्य नियमनं क्रियते। किन्तु प्रश्नः भवति, यतोहि एतस्मिन् अध्याये कुत्रापि धातोः इति सूत्रस्य अधिकारः नास्ति, एतस्मिन् पादेपि नास्ति। तर्हि कथं धातोः इत्यस्य अनुवृत्तिरत्र स्यात्? तत्र एतस्मिन् प्रश्ने अत्र समादधाति भाष्यकारः, एवं तर्हि धातुः इति प्रकृतं वर्तते, अर्थात् प्रकरणप्राप्तं धातोः ग्रहणम् अत्र सम्पद्यते। प्रश्नः भवति, क्व प्रकृतम्, अर्थात् क्व धातोः इति लिखितं वर्तते। उच्यते भूवादयो धातवः इति सूत्रम् एतस्मिन् पादे एव पठितं, तच्च आद्यं सूत्रं वर्तते, तस्मात् धातुः इत्यस्य अनुवृत्तिः भवति। अत्र विषये आक्षेपः भवति, भूवादयो धातवः, अत्र धातवः इति प्रथमान्तत्वे निर्दिष्टम्। अत्र तु आवश्यकता वर्तते पंचमी निर्दिष्टस्य, तो पंचमी प्रथमान्तत्वे निर्दिष्टस्य धातवः इत्यस्य अत्र पंचमी निर्दिष्टेन तत्र स्थितिः कथं भवितुमर्हति इति धिया आक्षेपः भवति। तद्वै प्रथमादृष्टं पंचमीदृष्टेन चेहार्थः इति प्रश्नः भवति। भाष्यकारः तस्य समाधानं विददाति, अर्थात् विभक्ति विपरिणामो भविष्यति, अर्थात् अनुवृत्तस्य पदस्य यत्र संबंधः तेन रूपेण तस्य कार्यस्य सत्त्वात् यद् विभक्त्यन्तं पदं वर्तते, अनुवृत्तस्यापि पदस्य तद् विभक्त्यन्तत्वेन विपरिणामः भवति। यतोहि अनुदात्तङ्गितः इत्यत्र पंचम्यन्तं पंचमी वर्तते, अतः अनुवृत्तं यत् धातवः इति पदं तदपि अत्र विभक्ति विपरिणामेन तत्र पंचम्यन्तम् एकवचनान्तं च भवति। फलतः अत्र धातुः इति रूपेण तस्य सम्बन्धः भवितुमर्हति। प्रश्नः भवति, अर्थात् विभक्ति परिणामो भविष्यति इति भवान् कथयति, एवं रूपम् उदाहरणं कुत्रापि दृष्टं वा अथवा स्वतः एव भवता इत्थं विधीयते इति प्रश्नः भवति। एतस्य समाधानं क्रियते
लोके एव एतस्य विषये तत्र प्रमाणं वर्तते। लोकव्यवहारे तथा भवति। यदा कश्चन वदति उच्चानि देवदत्तस्य गृहाणि, देवदत्तस्य गृहाणि उच्चानि वर्तन्ते, आमन्त्रयस् इति वाक्यम्। अत्र आमन्त्रयस् इति क्रियापदं वर्तते। इति क्रियापदे देवदत्तस्य इति षष्ठ्यन्तं पदं तस्य अन्वयः आमन्त्रयस् इति क्रियया न भवितुमर्हति। फलतः देवदत्तस्य इति षष्ठ्यन्तं पदं तत्पदम् अत्र आमन्त्रयस् इति वाक्ये तस्य अनुवृत्तिं विधाय तच्च पदं द्वितीयान्तत्वेन विपरिणमते तदा भवति एनं देवदत्तम् आमन्त्रयस्व एव रूपेण तस्य तात्पर्यं गम्यते। एवमेव अपरत्रपि वाक्यं वर्तते देवदत्तस्य गावो अश्वा हिरण्यञ्च। एतद् वाक्यं वर्तते। एते गावः अश्वाः एतद् हिरण्यं देवदत्तस्य वर्तते। देवदत्त इति तत्रापि षष्ठ्यन्तं पदम्। अनन्तरम् एतत् सर्वं ज्ञात्वा पश्चात् कथयति आढ्यो वैधेयः। अत्र आढ्यः वैधेयः इति प्रथमान्तं पदं वर्तते। आढ्यः इत्यपि वैधेयः इत्यपि। तर्हि तत्र देवदत्तस्य इति षष्ठ्यन्तस्य अन्वयः न भवितुमर्हति। फलतः तत् पदं देवदत्तस्य षष्ठ्यन्तं पदम् अत्र प्रथमान्तत्वेन विपरिणाम्य तत्र अन्वितं भवति। तेन देवदत्तः इति तस्य अनुदेवदत्तः आढ्यः वैधेयः। अत्र एवमेव यथा अत्र वाक्यद्वये पुरस्तात् षष्ठी निर्दिष्टं सत् अर्थात् प्रथमा निर्दिष्टं भवति, द्वितीया निर्दिष्टं च भवति। अर्थात् एनं देवदत्तम् एव रूपेण द्वितीया निर्दिष्टं भवति। देवदत्तः एव रूपेण आढ्यो वैधेयः देवदत्तः इत्यत्र देवदत्तः इति प्रथमान्तेन निर्दिष्टं भवति। एवमेव अत्रापि भूवादिवो धातवः इत्यत्र यः धातवः इति बहुवचनान्तं प्रथमान्तं यत् पदं तत् अनुवर्तमानम् अनुदात्तगितात्मनेपदम् इति सूत्रे तत्र पुरस्तात् प्रथमान्दिष्टं सत् अर्थात् पंचमी निर्दिष्टम् अत्र भविष्यति धातोः इत्येव रूपेण भविष्यति। फलतः तत्र अनुदात्तात् गीतः धातोः आत्मनेपदस्य विधानं भवति। यथा इत्थं परिकल्पते तदा न कुत्रापि दोषः। एवं रूपेण सम्यक् व्याख्यानं भगवता भाष्यकारेण विहितम्। यद्यपि सिद्धान्तकौमुद्याम् एतस्य सूत्रस्य या वृत्तिः वर्तते तत्र उपदेशे इति पदस्यापि सम्बन्धः तत्र कृतः भट्टोजीदीक्षितेन। अतएव तत्र तस्य वृत्तिः भवति सूत्रस्य यत् अनुदात्तेत उपदेशे योगित् तदन्ताच्च धातोः लस्य आत्मनेपदं स्यात्। अत्र उपदेशे इत्यस्यापि सम्बन्धविधानं भगवता भाष्यकारेण कृतम्। तो अत्र तथा विधानात् अत्र उपदेशे इत्यस्यापि सम्बन्धविधानात् पुनः कश्चन दोषः नापतति। यद्यपि धातुः कथनेनैव तत्र उपदेशत्वं सिद्ध्यति, तो अनुदात्तेत् गितो धातुः तस्मात् आत्मनेपदं स्यात् इत्येव अर्थः क्रियते चेत् तदापि न कश्चन दोषः, स्वतः एव तत्र उपदेशत्वम् आगच्छति। किन्तु स्पष्टप्रतिपत्तये अनुदात्तेत् उपदेशयोगिन् तदन्ताच्च धातोर्लस्य स्थाने आत्मनेपदं स्यात् इति व्याख्यानं
तत्र भट्टोजी दीक्षितेन विहितम्। फलतः अत्र उपदेशे इत्यस्यापि सम्बन्धः क्रियते, यतो हि उपदेशे इत्यस्य प्रयोगे सति चङ् अङ् प्रत्यय विषये दोषः दत्तः। तत्र उपदेशे एव चङ् ङित् वर्तते, अङ् ङित् वर्तते, तस्यापि बाधना धातु इत्यनुवृत्तिः। फलतः धातु इत्यस्यापि अनुवृत्तिर्भवति वायु धातवः इति पंचम्यत्वेन विपरिणम्य। अथ च अत्र उपदेशे इत्यस्यापि सम्बन्धः क्रियते। तेन अनुदात्तेत् उपदेशे ङित् तदन्ताच्च धातोः आत्मनेपदं स्यात् इति एतस्य सूत्रस्य अर्थः तत्र निष्पद्यते। अधुना भाष्यकारः एतस्मिन् विषये विचारयति किमर्थं पुनरिदमुच्यते, अर्थात् एतस्य सूत्रस्य उपदेशस्य प्रयोजनं किम्। यतो हि आत्मनेपद संज्ञकाः तङ्गादयः एवं परस्मैपद संज्ञकाः तिवादयः। तो तादयः ये सन्ति ते स्वतः एव आत्मनेपद संज्ञकाः तङ्गानाम् आत्मनेपद इति सूत्रेण तेषाम् आत्मनेपद संज्ञा वर्तते। तेषां विधानं तिप्तसि इति सूत्रेण स्वतः स्यात्। यथा प्रश्नपदानां विधानं भवति तथैव एतेषां विधानं स्यात्। किमर्थं तर्हि अनुदात्तनिदात्मनेपदम् इत्यादिकं सूत्रं वर्तते, किं प्रयोजनम् इति मत्वा प्रश्नः वर्तते किमर्थं पुनरिदमुच्यते। किं विहितानां लादेशानाम् अनेन नियमः क्रियते अथ वाक्यैकवाक्यतया विधिः आश्रियते। प्रश्नस्य तात्पर्यम् इदं वर्तते इति कैयटः व्याख्याति। अर्थात ये लादेशाः विहिताः, तो विहितानां लादेशानाम् अनेन नियमः क्रियते यत् लादेशस्य स्थाने अनुदात्ताः ये धातवः अनुदात्तेतः ये धातवः ङिताः ये धातवः सन्ति तेभ्यः आत्मनेपदस्यैव विधानं भवति, परस्मैपदस्य विधानं भवति। एवं रूपेण नियमः क्रियते अथवा एतस्य सूत्रस्य अपि एकवाक्यता विधानेन कार्यं क्रियते। यथा शेषे प्रथमा इत्यस्य एवं द्विवचनैकवचने इत्यस्य एकवाक्यता भवति तिप्तसि इति सूत्रेण सह, तथैव एतस्यापि सूत्रस्य एकवाक्यता तिप्तसि सूत्रेण भवति वा, तादृशीं वाक्यैकवाक्यताम् आदायैव अत्र तादृशः विचारः तत्र विधित्वं परिकल्पते। किम अत्र विचारः इति धिया अत्र किमर्थं पुनरिदमुच्यते इत्यस्मिन् विषये अत्र प्रश्नः सञ्जातः। अत्र वाक्यैकवाक्यतया इत्यस्य विषये नागेशः प्रतिपादयति आपाततः अवान्तर वाक्यार्थबोधोत्तरं वाक्यैकवाक्यतया महावाक्यार्थबोध। अर्थात पूर्वम् आपततः अवान्तर वाक्यार्थबोधः, तस्य बोधोत्तरं वाक्यैकवाक्यतया महावाक्यार्थ। महावाक्यार्थ नाम तत्र लक्ष्य संस्कारकं यद् वाक्यं तद् लक्ष्य संस्कारकं वाक्यं महावाक्यं कथ्यते, यत् अनेकैः सूत्रैः सह अथवा द्वाभ्यां सूत्राभ्यां वा सह तत्र मुख्यवाक्यस्य विधिवाक्यस्य तत्र तेन सह विधिवाक्येन सह एकवाक्यतां विधाय महावाक्यं सम्पद्यते लक्ष्य संस्कारकं। तो लक्ष्य संस्कारकं यद्वाक्यं तदेव महावाक्यं कथ्यते। तो अत्र महावाक्यार्थबोधः इत्यर्थः। अतएव वाक्यैकवाक्यता इत्यस्य कथनं वर्तते। एतस्य समाधान विषये कथयति भाष्यकारः आत्मनेपदवचनं नियमार्थम्। अर्थात अत्र एतत् सूत्रं यद् वर्तते तद् वाक्यैकवाक्यतया
तत्र महावाक्यार्थबोधोत्तरं लक्ष्य संस्कारक महावाक्यत्वेन तस्य उपयोगार्थम एतत् सूत्रं नास्ति, अपि तु नियमार्थं वर्तते। अत्र तस्य सूत्रस्य तिप्तजीत्यस्य नियमनं विधाति। यत् धातुश्चेत् गित् वर्तते अनुदात्तेत वर्तते, तस्मात् विहितस्य लस्य तिवादयश्चेत् तर्हि आत्मपदसंज्ञका एव स्युः नान्ये। एवं रूपेण विधानं भवति, तत्र नियमनं करोति एतत् सूत्रम्। एकवाक्यतायां भावनी संज्ञा आश्रयेण इति वाक्यभेद एव आश्रीयते, तेन एकवाक्यता अत्र न क्रियते, यतोहि तत्र भावनी संज्ञा आश्रयणं भवति। अतएव नियमाश्रयेण लाघवम् इति कृत्वा नियमः आश्रीयते इति कैयटः व्याख्याति। एतस्य व्याख्यानं सम्यक्तया नागेशः कथयति। लादेशाश्रय संज्ञा मूल विधाने अन्योन्याश्रयापत्ते अन्याश्रयपत्ति भवति लादेशाश्रय संज्ञा मूल विधाने पदम, यतोहि अत्र लादेशे सति तत्र तेषां संज्ञा विधानं भवति। संज्ञकस्य च लस्य स्थाने विधानम् इति अन्योन्याश्रयः। यतोहि अत्र संज्ञा आत्मनेपद संज्ञा परस्मैपद संज्ञा कस्य भवति? लकारस्थाने विहितस्य। लः परस्मै लादेशाः परस्मैपद संज्ञा स्युः। अनन्तरं तङ्गानामात्मनेपदं लादेशाः तङ् आनौ च आत्मनेपद संज्ञकौ भवतः। तत्र लकारस्य स्थाने तेषां विधाने सत्येव तेषां संज्ञा विधानम्। लकारस्य स्थाने विधानं कदा स्यात्? धातुः विहितानां लकाराणां स्थाने यदा तेषाम् आत्मनेपदादि पद संज्ञा आत्मनेपद संज्ञा विधानं पूर्वं स्यात्, अनन्तरमेव तेषां विधानं भवति। तो संज्ञायां सत्यां लकारस्थाने विधानम् एवं लकारस्य स्थाने विधाने सति संज्ञाकरणं, तर्हि कथमत्र संज्ञाकरणं भवितुमर्हेत्? एवं भूतः अन्योन्याश्रय दोषात् तिष्ठति। फलतः अत्र विचार्य क्रियते तत्र भावनीं संज्ञाम् आदाय, अर्थात् ये लादेशाः लकारस्थाने सति आत्मनेपद संज्ञां तत्र लप्सेरन् परस्मैपद संज्ञां लप्सेरन् तेषां विधानं तत्र अनुदात्तङ्गितः भवति। शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदस्य तत्र विधानं भवति परस्मैसंज्ञकस्य। अतएव अत्र आपदतः अवान्तरवाक्य एवं तत्र एकवाक्यतायां भावनी संज्ञाश्रेण्या भवति, वाक्यभेदस्य आश्रयणं क्रियते, अतः नियमः क्रियते। नियमविषये अत्र एतादृशं स्वरूपं न भवति। अत्रैव लादेशाश्रय संज्ञा मूल विधाने अन्योन्याश्रयापत्तेः अनुदात्तक इत्यादौ भावि संज्ञाश्रेण्या स्यात्। अनुदात्तगितो लस्य स्थाने ते तिवादयो भवन्ति, येषां जातानाम् आत्मनेपद संज्ञा भविष्यति इति रूपम् आदाय अत्र एकवाक्यता विषय चिन्तनं भवति इति कैयटस्य तात्पर्यं विदाति। वाक्यभेदेपि एतन्मुख निरीक्षणेनैव लक्ष्य संस्कारं तिवादि सूत्रं न ततः स्वतन्त्रम् इति रूपेण कैयटस्य व्याख्यानम् अत्र भवति। फलतः अत्र नियमार्थत्वपक्षे अन्येषां प्राप्तानाम् एतत् सामर्थ्यात् निवृत्तिः भवति। अर्थात् ये आत्मनेपद संज्ञकाः तिवादयः सन्ति तत्र तेषामेव विधानं भवति, ये आत्मनेपद संज्ञकाः न सन्ति तेषां विधानं भवति इति एकवाक्यता पक्षात् एतस्मिन् पक्षे लाघवं वर्तते इति एवं रूपेण एतस्य विचारः भवति। अत्र प्रश्नः भवति
किमुच्यते नियमार्थो अयम इति न पुनः विद्यार्थोऽपि स्यात्। अर्थात अयम नियमार्थः भवति, विद्यार्थः कथं न स्वीक्रियते, यतो हि एकवाक्यताश्रयेण तेषाम् एतस्य विद्यार्थता अपि आगन्तुमर्हति, नियमार्थता एव कथम् एतस्य सूत्रस्य स्वीक्रियते इति प्रश्नः भवति। एतस्य विषये उच्यते लविधानात् विहितम्, लविधानात् ही आत्मनेपद परस्मैपदं च विहितम्। अर्थात यावत् लकार स्थाने विधान न भवति तावत् तस्य आत्मनेपद संज्ञा परस्मैपद संज्ञा न भवितुमर्हति। अस्माद् हेतोः अत्र नियमार्थता एतत् स्वीक्रियते, विध्यर्थः न स्वीक्रियते। एवं रूपेण अतीव तत्र सूक्ष्मं विवेचनम् एतत् सूत्रस्य वर्तते, यतो हि अधिकस्य विवेचनस्य समयः नास्ति इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।